अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। तैत्तिरीयोपनिषदि आत्मषट्के प्रथमं षट्कं तत्र चतुर्थो मन्त्रः सुबोधिनी भाष्यानुगुणं गोपालानन्दस्वामिभिः अनुगृहीतः। यस्सर्वज्ञः सर्वविच्चयस्यैष महिमा भुवि तं नमामि घनश्यामम् अक्षरात् परतः परम्। चतुर्थो मन्त्रः तमभ्यदवत्तस्याभिदत्तस्य मुखं निरभिद्यत यथाण्डम् मुखाद्वाग्वाजोऽग्निः नासिके निरभिद्येत नासिकाभ्यां प्राणः प्राणाद्वायुः अक्षिणी निरभिद्येत पक्षीभ्यां चक्षुश्चक्षुषादित्यः कर्णौ निरभिद्येतां कर्णाभ्यां श्रोत्रं श्रोत्राद्दिशः त्वं निरभिद्यता त्वचो लोमानि लोमभ्यवोषधि वनस्पतयः हृदयं निरभिद्यत हृदयान्मनः मनसश्चन्द्रमाः नाभिर्निरभिद्यत नाभ्याः अपानः अपानाद्वायुः शिष्णं निरभिद्यत शिष्णाद्रेतः रेतस आपः। इतः प्राक्तने मन्त्रे इमेनु लोकाः लोकपालान्नुसृजा इति सः ईक्षत। सः अद्भ्यः एव पुरुषं समुद्धृत्य अमूर्च्छयत्। तत्र भोगस्थानसृष्ट्यनन्तरं भोगकर्तॄणां लोकानां पुरुषाणां सृष्टिम् अकरोत्। इदानीं पुनः अग्रे लोकपालसृष्टिमेव अनुवर्तयति। तम् अभ्यतपत् तं पुरुषम् अभ्यतपत् पुरुषमुद्दिश्य तपः अकरोत् संकल्पमकरोत् इत्यर्थः। परमपुरुषः अस्य पुरुषस्य सृष्ट्यनन्तरं पुरुषस्य परस्तात् किं सृष्टं भवेत् इत्येतस्मिन् विषये संकल्पमकरोत्। तपः अभ्यतपत् इत्येवं रूपेण उच्यते। तपः इत्यस्य कृते तु कायक्लेशरूपं तपः इत्येवं रूपेण उच्यते। अत्र तु तपः इति चेत् संकल्पं। परमपुरुषः तु कायक्लेशरूपं तपः न करोति। यदि कदाचित् करोति तर्हि अस्मत्कृते शिक्षार्थं कृत्वा दर्शयति। अत्र तु तपः इति चेत् संकल्पः। यस्य ज्ञानमयं तपः इत्येवं रूपेण मुण्डकोपनिषदि उच्यते। तस्य तपः इति चेत् ज्ञानमयं तपः। ज्ञानं ज्ञानपूर्णमेव तपः, संकल्परूपमेव तपः इत्यर्थः। पुरुषस्य सृष्टिरकरो अभवत्। पुरुषस्य परस्तात् सृष्टं भवेत् खलु, सृष्टिर्भवेत् खलु, तदर्थं ज्ञानमयं तपः आचरितवान्, संकल्पं कृतवान् इत्यर्थः। तस्य अभितप्तस्य मुखं निरभिद्यत यथाण्डम्। अभितप तपः
तपः अभितपः अभितः तपः अभितः संकल्पम् कस्मात् पुरुषात् किं सृष्टं भवेत् कथं सृष्टं भवेत् कुत्र सृष्टं भवेत् सर्वमपि पूर्णरूपेण चिन्तयति सः परमपुरुषः अतः अभितपः करोति अभितः संकल्पं करोति पूर्णरूपेण सांगोपांगं संकल्पं करोति एकं लघु वस्तु विशेषं जगति तले सृजति इति चेत् एतस्य कृते अंगप्रत्यंगरूपेण अस्य भोगकर्ता कः अस्य स्रष्टा कः अस्य सर्जनं कया सामग्र्या करोति सा सामग्री कस्मात् आयाति सा सामग्री एवञ्च एतद्वस्तु अनयोः कः सम्बन्धः केन सम्बन्धेन तद् आयाति कः आनयति कस्य कर्मानुगुणम् एतदत्र आयाति कुत्र निर्मितं भवति निर्मितं वस्तु कुत्र पैकिंग भवति पैकिंग भूत्वा कुत्र गच्छति गत्वापि तत् तम् आप्नोति कम् आप्नोति सर्वं सांगोपांगं पूर्वं विनिश्चितमेव अतएव वयमपि वदामः अस्मत्कृते यद् भोगार्थं वर्तते तत् पूर्वमेव निश्चितं परमपुरुषेण मया एतदेव वस्त्रम् अद्य धर्तव्यम् एतादृशमेव धर्तव्यम् एतद् वस्त्रम् एतस्मात् आगच्छेत् अस्य प्रक्षालनं एषः कुर्यात् प्रक्षालितं वस्तु एतद्रूपेण मत्समीपे आगच्छेत् इदं धृत्वा अहम् एतादृशस्थानं गच्छेयम् एतद् दर्शनम् अन्यस्य कृते किम् आधारेण भवति सर्वं पूर्वविनिश्चितमेव मत्कर्मानुगुणं भवत्कर्मानुगुणम् अन्यकर्मानुगुणं ये ये सम्मिलिताः भवन्ति तेषां सर्वेषां कर्मानुगुणं सर्वं पूर्वं विनिश्चितमेव संकल्पितमेव परमपुरुषेण अस्मत्कर्मानुगुणं स्पष्टरूपेण विनिश्चित्य योजितमेव भवति अद्य राजोपचारार्थं भवता न गन्तव्यम् इत्येतदपि पूर्वनिश्चितं न गन्तव्यम् अत्र स्थातव्यम् इत्यपि निश्चितम् आवयोः सम्बन्धः अद्य भवेत् मयापि न गन्तव्यम् इत्येतदपि पूर्वनिश्चितं विनिश्चितत्वादेव हेतोः आवयाः सम्पर्कः अत्र भवति एवं रूपेण भवत्कृते इच्छा अस्ति उत न मत्कृते इच्छा अस्ति उत न मया तु पाठनीयमेव यतोहि पूर्वं विनिश्चितम् एतत् कर्मानुगुणत्वेन रूपेण अतः परमपुरुषः तपः करोति संकल्पं करोति अभितपः अतः वदन्ति तस्य अभितप्तस्य ज्ञायते पूर्वं सांगोपांगं संकल्पितस्य इत्यर्थः तस्य मुखं निरभिद्यत यथा अंडं यथा पक्षिणः अंडं मुखं निष्कासयति नाम विस्तारयति तस्मात् बहिः शावकः आगच्छति शिशु पक्षिविशेषः बहिरागच्छति तथा परमपुरुषः स्वकीयं मुखं विस्तारयति अस्माकं सृष्टिर्भवति स्वकीयं मुखं विस्तारयति ऋग्वेदः यजुर्वेदः सामवेदः इत्यादि रूपेण विद्यमानाः सर्वेऽपि सृष्टाः भवन्ति विश्वरूपस्वरूपः सः परमपुरुषः मुखं विस्तारयति सृष्टिर्भवति मुखं पिहितं करोति लयो भवति सर्वं संकल्पानुगुणमेव कथं निरभिद्यता इत्यस्य कृते दृष्टान्तं ददाति यथा अंडस्य मुखं विस्तृतं भवति तस्मात् बहिः शावकः आयाति तथा सृष्टिर्भवति इत्यर्थः तस्य अभितप्तस्य मुखं निरभिद्यत यथाण्डम् रन्ध्रम् अभवत् तत्पक्षिणः अङ्गवत् मुखात् किं भवति मुखं विस्तृतं भवति चेत् मुखात् वाक् आगच्छति खलु वाक् आगतमिति चेत् किं वाक् परमपुरुषस्य वाक् इति चेत् वेदः चतुरो वेदाः शाखा प्रशाखादिरूपेण
संहिता ब्राह्मणम् आरण्यकम् इत्यादिरूपेण 18 पुराणादिरूपेण इतिहासपुराणादिरूपेण पूर्णरूपेण वागिन्द्रियम् इत्याकारकं तस्मात् बहिरायाति वाचः करणं यत् वागिन्द्रियं तत् निरभिद्यता सृष्टमभवत् अतः विभिद्य तद् वागिन्द्रियं बहिरागतम् इत्यर्थः वागिन्द्रिय अधिष्ठातृ देवता अग्निः अतः अग्निः जातः केवलं तत्तदिन्द्रियमेव न सृजति तस्य इन्द्रियस्य वस्तुनः अधिष्ठातारमपि परमपुरुषः निर्माति केवलं शिशुं न जनयति तस्य अधिष्ठातारं पितरमपि पूर्वमेव नियोजयति मातरमपि आयोजयति एतस्मादेव गर्भादागच्छति गर्भादागतस्य शिशोः तस्य संरक्षणार्थं सेवार्थं पूर्वमेव सेवकादीनपि निश्चिनोति अधिष्ठातृदेवताः अपि तस्य परिरक्षणार्थं बहिः स्वतः एव आयान्ति इन्द्रियम् इन्द्रियाधिष्ठातृदेवता मुखं निरभिद्यत यथाण्डं मुखाद् वाक् वाचो अग्निः है ना अग्निः वाचोऽग्निः तत्रैव सुबोधिनीं पश्यन्तु स्पष्टरूपेण उपपादयन्ति तमभ्यतपत् सः तं पिण्डं पुरुषविधम् उद्दृश्य आनन्दभाष्यं सुबोधि अथ स परमात्मा तं पुरुषम् अभ्यतपत् पुरुषम् अभ्यतपत् संकल्पोष्मणा अभ्यतपत् नाम तपः अभवत् वर्तते तपः नाम तापः ऊष्मरूपं तापः ऊष्मरूपं तापः किं संकल्परूपम् ऊष्म सः वस्तुतः सृष्टिः कथं भवति ऊष्मणा भवति यदि औष्ण्यम् अपेक्षितं पाकः अपेक्षितः परमपुरुषस्य परस्तात् ऊष्म किं संकल्परूपम् ऊष्म अतः संकल्परूपम् ऊष्म इति संकल्परूपं तेजः अतः संकल्पविशेषगोचरम् अकरोत् अयं लोकपालादि निर्माणद्वारकं भवतु यत् अयं लोकपालादि निर्माणद्वारा भवतु लोकपालाः ये अग्निः इन्द्रः यमः निरुतिः वरुणः सोमः कुबेरः वायुः ईशानः इत्यादिरूपेण लोकपालाः भवन्ति खलु अत्र अग्निरूपलोकपालः वागीन्द्रियस्य लोकपालादिपूर्वकं सृष्टिर्भवतु तस्य अभितप्तस्य संकल्पगोचरीकृतस्य मुखं निरभिद्यत यथाण्डं पक्षिणः निस्सरतः निस्सरण अवकाशम् आपादयत् यथा अण्डं विदीर्यते तथा निरभिद्यत अण्डस्य विदरणं भवति कदा पक्षिणः ऊष्मसम्बन्धेन पक्षिणः तेजस्सम्बन्धेन अण्डस्य उपरि आगत्य सः पक्षिविशेषः उपविशति औष्ण्यसंस्पर्शो भवति अण्डं निरभिद्यते अण्डस्य भेदं भवति अण्डं स्वचञ्चुना सन्ताड्यापि भेदयितुं शक्यते परन्तु एवं तु न करोति ऊष्मसंयोगेन एव तस्य विभेदः यथा भवेत् तथा करोति परमपुरुषः सृष्टिं यथागतमपि कर्तुं शक्नोति परन्तु एवं न करोति पूर्वापरं सर्वमपि विचिन्त्य तपः आचर्य समझ में आ रहा है चिन्तनं कृत्वा पूर्णरूपेण एषः कः चेतनः एतस्य अनाद्यविद्यासञ्चितकर्मप्रवाहः कः एतस्य प्रारब्धकर्मादिकं किम् एतस्य जन्यादिकं कुत्र भवेत् यतोहि एतस्य कर्म अनुभवादिकं कीदृशं भवेत् तदनुगुणत्वेन रूपेण तं तत्रैव सृजति यथा सृज्यते चेत् तत्कृते तत्तादृशः कर्मभोगः भवति तथैव सृजति
तत्क्रमेणैव सृजति तमेव योजयति पूर्वापरमपि तादृशमेव योजयति तत्कृते सुखदुःखादिकं गृहव्यवस्थादिकम् आवासादिकं भोजनादिकम् अन्नपानादिकं सर्वं यादृशं भवितव्यं तत्सर्वमपि योजयति विचिन्त्य करोति सामान्यरूपेण इन्द्रियादिकमपि भवति चेत् इन्द्रियादिकमपि तत् कार्यं कुर्यात् खलु कार्यं किं द्वारा करोति परमपुरुषः स्वकीयलोकपालद्वारा कारयति अतः तत्तत्पालकादिसहितमेव परमपुरुषः सर्वं सृजति यथा पिता माता पित्रादिपालकसहितमेव शिशुं सृजति तथा तत्तदिन्द्रियादिकमपि तत्तत्पालकादिसहितमेव तत्तद्देशादिकमपि तत्तद्लोकपालादिसहितमेव परमपुरुषः सृजति तद्वारा एव सर्वं कारयति सः एव करोति परन्तु तद्वारा कारयति सङ्कल्पः एतस्य अतः तदीयसङ्कल्पानुगुणमेव सर्वे चरन्ति अटन्ति आगच्छन्ति गच्छन्ति अथैव उक्तं तेन विना तृणमपि न चलति अतः संवृतं मुखं निरभिद्यत विवृतम् अभूत् यथा अण्डस्य भवति तथा अस्य मुखं विवृतं भवति वाक् सुप्तं भवति वाक् सञ्चारणार्थम् अग्निरूपस्य लोकपालस्यापि सर्जनं करोति मुखाद् वाक् भविष्यत् प्राण्युपकरणभावम् आपत्स्यमानं वागाख्यकरणं भविष्यत् प्राण्युपकरणभावम् यद्यत् प्राण्यादिकं भविष्यन्ति तेषां सर्वेषां कृते उपकरणमपेक्षितम् उपकरणं वागिन्द्रियरूपमपि उपकरणम् अतः तत्तादृशं वागाख्यकरणं सः प्राभवत् न मुखं वाचः प्रकृतिः जातावेकवचनं वागभवत् इत्यस्ति खलु वागीन्द्रियाणि निखिलानि खलु तत्र जात्येकवचनस्वरूपम् एतत् इत्यर्थः प्राभवत् उत्पन्नमभवत् न मुखमेव वाचः प्रकृतिः अहङ्कारस्य हि विकृतिः सा मुखमेव वागिन्द्रियस्य प्रकृतिः इत्येवं रूपेण नास्ति तत्र अहङ्कारादेव सर्वं जनिः भवति सा परमपुरुषः सः परमपुरुषः प्रकृतेः महतः अहङ्कारः अहङ्कारात् पञ्चतन्मात्राणि पञ्चेन्द्रियाणि सर्वं सृजति खलु अतः अहङ्कारप्रभवाः इमे एवं तु परमपुरुषः तद्वारा सृष्टिं करोति इत्येतत् तत्र उपपाद्यते इत्यर्थः सा किन्तु निस्सरतो वाग्जातस्य निस्सरणावधिः गङ्गायाः इव हिमवान् वाक् झरिः प्रवाहरूपेण आयाति निस्सरणम् इत्युक्तं तत् कथमिति चेत् गङ्गा यथा निस्सरति तथा अतः गङ्गायाः इव हिमवान् हिमवत्पर्वतात् यथा गङ्गा निस्सरति तथा तस्य विराट्पुरुषस्य परमपुरुषस्य मुखारविन्दात् गङ्गा इव वाक् निस्सरति अतः मुखात् इत्येवं रूपेण पञ्चमी विभक्ति मुखात् बहिरागच्छति खलु पतति मुखात् पतति इत्यर्थः तत्र किमस्ति पञ्चमी अपादाने पञ्चमी खलु तस्मात् निपतति यथा गङ्गा हिमवत्पर्वतात् निपतति तथा वाक् परमपुरुषस्य मुखात् निपतति झरिरूपेण बहिरायाति इत्यर्थः वाचोऽग्निः वाचः प्रभवस्थानं किमिति चेत् अग्निः नाम वाचः लोकपालः अग्निः अग्निरूपं तमपि सृष्टवान् किमिति त्वं तस्य वागिन्द्रियस्य परिरक्षणं परिपालनं करोतु वाचः ल्यब्लोपे पञ्चमी वा वाचः इत्यस्ति खलु वाचोऽग्निः वाचः अग्निः इत्यस्ति नाम पञ्चमी विभक्तिः इत्यर्थः वाचोऽग्निः इति
वाचम् अधिष्ठाय अग्निः मुखात् प्राभवत् इत्यर्थः। वाग्रूपम् इन्द्रियम् अधिष्ठाय तस्मादेव अग्निरूपः लोकपालः सृष्टः अभवत् तस्य परमपुरुषस्य मुखात्। यतोहि सः परमपुरुषः विराट् रूपः विश्वरूपस्वरूपः तस्य मुखादेव सर्वं सृष्टं भवति। मुखात् वागिन्द्रियं तस्य पालकरूपेण अग्नेः अपि सृष्टिः अभवत् इत्यर्थः। यत् नासिके निरभिद्येत पूर्ववदेव पुनः तदनन्तरं तत्र वाक्यमस्ति खलु किमस्ति तत्र वाचोऽग्निः नासिके निरभिद्येत नासिकाभ्यां प्राणः प्राणाद् वायुः। पूर्ववदेव यथा वागिन्द्रियस्य सृष्टिः अभूत् यत् मुखात् वाक् मुखं निरभिद्येत इत्युक्तम् अत्र नासिके निरभिद्येत इत्येवं रूपेण नासिकायाः सृष्टिः नासिकाभ्यां प्राणस्य सृष्टिः प्राणवायोः सृष्टिः प्राणस्य मुख्यप्राणस्य तस्य अधिष्ठाता तु वायुः। अतः वायुरूपस्यापि तस्य अधिनायकस्य लोकपालस्यापि सृष्टिं सः विराट् पुरुषः अकरोत्। नाम विराट् पुरुषस्य तस्य संकल्पात् तदीयस्वरूपात् मुखात् नासिकाभ्यां चक्षुषः इत्येवं रूपेण तस्मादेव सम्पूर्णा सृष्टिः अभवत् इत्येतत् दर्शयितुमत्र उपपादयति इत्यर्थः। पूर्ववदेव निस्सरिष्यमाण निस्सरणो उपयुक्त अवकाशविशिष्टम् अभूत् इत्यर्थः। नासिके निरभिद्येतां निस्सरति निस्सरणं भवति बहिरागच्छति निस्सरणं भवति चेत् अवकाशयुक्तत्वेन रूपेण बहिरागच्छति नाम सावकाशं बहिरागतम् इत्यर्थः। तत् किं प्राणविशेषः इति। नासिकाभ्यां प्राणः इति घ्राणः लक्ष्यते। नासिकाभ्यां प्राणः इति चेत् नासिकाभ्यां घ्राणेन्द्रियम् इत्यर्थः। तत्र वागिन्द्रियम् इत्युक्तम् अत्र घ्राणेन्द्रियम् इत्यर्थे प्राणः इत्येवं रूपेण उच्यते। उपयुक्तमभूत् प्राणात् वायुः पूर्ववत् विद्यते तस्मात् सः अधिष्ठाता लोकपालः वायुः इत्यर्थः। वायुः देवविशेषः लोकपालः सृष्टः इत्यर्थः। परमपुरुषस्य तस्य नासिकाभ्यां समुत्पन्नः इत्यर्थः इति। अनन्तरम् अक्षिणी तदपि व्यक्तं पूर्ववदेव अक्षिणी निरभिद्येताम् अक्षीभ्यां चक्षुः चक्षुरिन्द्रियं अक्षीभ्याम् अक्षी इति चेत् तत् अवकाशस्थानम् एतत् अक्षी एतत् इन्द्रियस्य अवकाशस्थानं तस्मात् चक्षुः इति चेत् चक्षुरिन्द्रियं सूक्ष्मरूपं तत् सामर्थ्यं दर्शनसामर्थ्ययुक्तं तत् बिम्बप्रतिबिम्बरूपेण दर्शनं करोति खलु तत् तस्य परिपालनार्थं सः पुनः तत्रापि लोकपालस्य सृष्टिम् अकरोत्। दिशः अक्षिणी निरभिद्येताम् अक्षीभ्यां चक्षुः चक्षुष आदित्यः चक्षुषः तस्य चक्षुरिन्द्रियस्य अधिष्ठातदेवता लोकपालः कः इति चेत् आदित्यः। दिशः अनन्तरं दिशः दिगभिमानिदेवता विशेषः दिक् देशः अवकाशः आकाशः। लोमानि निरभिद्येत लोमानि इत्येते शरीरगत लोमाः इत्येते केशाः इत्यर्थः। तो केशाः इत्येते तस्य संस्पर्शः केशानाम् उत्पत्तिः त्वगिन्द्रियादेव भवति। अतः त्वक् निरभिद्येत नाम स्पर्शनेन्द्रियम् इत्यर्थः। स्पर्शनेन्द्रियस्य तस्य अधिष्ठाता कः इति चेत् तदपि वक्ति तस्य चक्षुषा कर्णौ निरभिद्येतां कर्णाभ्यां श्रोत्रं श्रोत्रात् दिशः। अनन्तरं कर्णस्य श्रोत्रेन्द्रियस्य सृष्टिः आकाशरूपेण कर्णाभ्यां तत्र श्रोत्रेन्द्रियं भवति श्रोत्रेन्द्रियस्य अधिष्ठाता दिग्रूपेण भवति तस्य उपपादनम् इत्यर्थः। अनन्तरं त्वं निरभिद्येत त्वगिन्द्रियस्य उत्पत्तिः त्वचः लोमानि लोमभ्यः ओषधिवनस्पतयः लोमभ्यः ओषधिवनस्पतीनां सृष्टिः तस्मात्
हृदयं निरभिद्यता अग्रवदति लोमानीति साहचर्यात् स्पर्शनेन्द्रियमुपपद्यते नाम लोमान् निरभिद्यता चेत् त्वगिन्द्रियं निरभिद्यता इत्येवं रूपेण अवगन्तव्यं यतोहि त्वगिन्द्रियं सम्पूर्णे शरीरे व्याप्य भवति एकत्र न भवति अतः इति ओषधिवनस्पतयः तदभिमानिदेवता लोमाः तस्य अभिमानिदेवताः ओषधिवनस्पतिरूपेण विद्यमानाः देवताः इत्यर्थः लोम्नामपि अयमेव अभिमानिदेवता लोम्ना ओषधिवनस्पतयः एव लोम्नामपि त्वगिन्द्रियस्यापि अभिमानिदेवता एवं रोमाणामपि अभिमानिदेवता स एव इत्यर्थः ओषधिवनस्पतयः तस्मात् हृदयम् एवं क्रमेण सर्वं सृष्टं भूत्वा अन्ततो गत्वा हृदयगमनस्यापि तत्र दृष्टिः भवति हृदयान् मनः इति तत्र हृदयान् मनः मनोरूपस्य इन्द्रियस्य दृष्टिः मनसः चन्द्रमाः नाभिः निरभिद्यता नाभिकमलम् इति अत एव उच्यते तत्र हृदयकमलस्य उत्पत्तिः नाभिकमलात् भवति इत्येवं रूपेण नाभ्या अपानात् मृत्युः अपानम् इत्येवं रूपेण अपानवायुः तस्य अधिष्ठातदेवता कः इति चेत् सः मृत्युरूपः अभिमानदेवता यमः इत्यर्थः इति अनन्तरं तत्र शिष्णं निरभिद्यत शिष्टाद्रेतः रेतस आपः शिष्णम् इत्येवं रूपेण विद्यमानं जननेन्द्रियं तस्यापि सृष्टिं सः परमपुरुषः अकरोत् इति रेतसहजनितं प्रजननेन्द्रियं लक्ष्यते तत्र रेतः अजनी इति चेत् कोऽर्थः चेत् प्रजननेन्द्रियम् उत्पत्तिसामर्थ्यं रेतोरूप रसविशिष्टं तत् इत्यर्थः तत्तादृशम् इन्द्रियं जननेन्द्रियम् इत्यर्थः तस्य अभिमानिदेवता तु आपः जलमेव तस्य अभिमानिदेवता अब्देवता इत्येवं रूपेण उच्यते एवं सकरणाः लोकाः करणसहिताः लोकाः नाम लोकपालसहिताः करणाः अपि अत्र सृष्टाः अभवन् सकरणाः लोकाः प्रादुरभवन् इति एतेषां लोकपालानां सृष्टिप्रक्रियाम् अत्र अस्मिन् मन्त्रे चतुर्थे मन्त्रे उपपादयति इत्यभिप्रायः तमभ्यतपत्तस्याभितप्तस्य मुखं निरभिद्यत यथाण्डम् मुखाद्वाग्वाचोऽग्निः नासिके निरभिद्येत नासिकाभ्यां प्राणः प्राणाद्वायुः अक्षिणी निरभिद्येत अक्षिभ्यां चक्षुश्चक्षुष आदित्यः कर्णो निरभिद्येत कर्णाभ्यां श्रोत्रं श्रोत्राद्दिशः त्वं निरभिद्यत त्वचो लोमानि लोमभ्य ओषधिवनस्पतयः हृदयं निरभिद्यत हृदयान् मनः मनसश्चन्द्रमाः नाभिर्निरभिद्यत नाभ्यापानोपानाद्वायुमृत्युः शिष्णं निरभिद्यत शिष्णाद्रेतो रेतस आपः हरिः ओम् इति प्रथमः खण्डः अथ द्वितीयः खण्डः ता एव एता देवता सृष्टा अस्मिन् महत्यर्णवे प्रापतन् अग्रे एतेषां लोकानां लोकपालानां कृते बुभुक्षा पिपासा इत्यादिकं भवति खलु तदाधारेणैव खलु भोगः अतः बुभुक्षा पिपासा अशनाया पिपासा अनयोः सृष्टिः अशना एवञ्च पिपासा एतत् सृष्टं न भवति चेत् कर्मानुगुण पुनः प्रवृत्त्यादिकम् एव न भवति वयं लोके प्रवृत्ताः भवामः किमर्थम् अस्माकं बुभुक्षां निवर्तयति
अस्माकं अशनायाः निवृत्त्यर्थं पिपासायाः शान्त्यर्थम् अतः मूलकारणभूतयोः तयोः अपि सज्जनं परमपुरुषः अस्मत्कृते अस्मत्कर्मानुगुणं भवतां कृतेपि बुभुक्षा भवति मत्कृतेपि भवति मत्कृते मत्कर्मानुगुणबुभुक्षा भवति भवत्कृते भवत्कर्मानुगुणबुभुक्षा भवति पिपीलिकादिकृमिकीटादीनां कृतेपि तत्तत् कर्मानुगुण एव बुभुक्षादिकम् अशनापिपासादिकं भवति इति तत्सर्वं सृष्टं भवति केषाञ्चित् कृते तु अशनापिपासा एव न भवति तदपि तेषां कर्मानुगुणं बहुकालपर्यन्तम् अचेतनवस्तूनां कृते अशनापिपासादिकमपि न भवति किमर्थं न भवति चेत् तेषां कर्मानुगुणं ते तु जडाः अचेतनाः बहुकालपर्यन्तम् एवमेव पतन्ति अग्रे कदाचित् परमपुरुषस्य अनुग्रहविशेष इव यथा अहल्या शापविमोचनमभूत् तद्वत् परमपुरुषस्य अनुग्रहविशेषेण जडानां च एतेषामपि पापविमोचनं भवति तेपि सुष्ठुचेतनाः औषधिवनस्पत्यादिरूपेण समागताः सन्तः पुरुषाः सन्तः विवेकिनोऽपि सन्तः सच्छास्त्र अधिकारिणोऽपि सन्तः भगवदुपासनयोग्यतादिकमपि अवाप्य अग्रे सरन्ति तत्सर्वमपि तत्तत् कर्मानुगुणमेव परमपुरुषः तदपि कथं पूर्वापर आलोचनादिसहितं साङ्गोपाङ्गं सृजति तदिदानीम् अग्रे पुनरपि द्वितीये खण्डे उपपादयति तत्कथमिति अग्रिमे वर्गे आलोकयामः।